श्रीगणेशाय नमः। अथ सोमस्तोत्रम्। ॐ अस्य श्री सोमस्तोत्रमहामन्त्रस्य गौतमऋषिः अनुष्टुप् छन्दः। सोमो देवता सोमदेवप्रीत्यर्थे जपे विनियोगः। वाङ् अङ्गुष्ठाभ्यां नमः। वीं तर्जनीभ्यां नमः। वूं मध्यमाभ्यां नमः। वैं अनामिकाभ्यां नमः। वों कनिष्ठिकाभ्यां नमः। वः करतलकरपृष्ठाभ्यां नमः। वां हृदयाय नमः। वीं शिरसे स्वाहा। वूं शिखायै वखट। वैं कवचाय हुं। वों नेत्रत्रयाय वखट। वः अस्त्राय फट्। भूर्भुवः स्वरोमिति। ध्यानम् श्वेताम्बरोज्ज्वलतनुं श्रितगन्धमाल्यं श्वेताश्वयुक्तरथगं सुरसेविताङ्घ्रिं दोर्भ्यां धृताभयगदं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम्। आग्नेयभागे शरथो दशाश्वश्चात्रि यामो नदीशश्च प्रत्यङ्मुखस्तश्चतुरस्पीठे गदाधरो नो वतुरोहिणी स। चन्द्रं नमामि वरदं शङ्करस्य विभूषणं कलानिधिं कान्तरूपं केयूर्मुकुटोज्ज्वलं वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विद्युतं प्रणमाम्यहं। श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रोल्लसन्मौलिं शशिनं प्रणमाम्यहं। सर्वं जगज्जीवयसि सुधारसमयैकरै सोमदेहि ममारोग्यं सुधापूरितमण्डलं। राजा त्वं ब्रह्मणानां च रमाया अपि सोदरः राजानाथस्तौषधीनां रक्षिमां रजनीकरः। शङ्करस्य शिरोरत्नं सारङ्गिणस्तु विलोचनं तारकाणामधीशस्त्वं तारयास्मान् महापदः। कल्याणमूर्ति वरद करुणारसवारिधे कलशोदधि सञ्जात कलानाथं कृपां कुरु। हीरावर्णसमुद्भूतं चिन्तामणिसहोद्भव कामितार्थां प्रत्यहित्वं कल्पद्रुमसहोदर। श्वेताम्बरः श्वेतविभूषणाढ्यो गदाधरः श्वेतरुचिर्द्विबाहो चन्द्रः सुधात्मा वरदः किरीटी श्रेयांसि मह्यं प्रददातु देवः। इदं निशाकरस्तोत्रं यः पठेत् प्रत्यहं नरः उपद्रवात् समुच्चेतो नात्र कार्या विचारणा। ॐ अस्य श्री सोमस्तोत्रमहामन्त्रस्य गौतमऋषिः अनुष्टुप् छन्दः। सोमो देवता सोमदेवप्रीत्यर्थे जपे विनियोगः। वाङ् अङ्गुष्ठाभ्यां नमः। वीं तर्जनीभ्यां नमः। वूं मध्यमाभ्यां नमः। वैं अनामिकाभ्यां नमः। वों कनिष्ठिकाभ्यां नमः। वः करतलकरपृष्ठाभ्यां नमः। वां हृदयाय नमः। वीं शिरसे स्वाहा। वूं शिखायै वखट। वैं कवचाय हुं। वों नेत्रत्रयाय वखट। वः अस्त्राय फट्। भूर्भुवः स्वरोमिति। ध्यानम् श्वेताम्बरोज्ज्वलतनुं श्रितगन्धमाल्यं श्वेताश्वयुक्तरथगं सुरसेविताङ्घ्रिं दोर्भ्यां धृताभयगदं
वरदं सुधांशं श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम् आग्नेयभागे सरथो दशाश्वश्चात्रि यजो यामो नदीशश्च प्रत्यङ्मुखस्तश्चतुरस्पीठे गदाधरो नो वतुरोहिणी स चन्द्रं नमामि वरदं शङ्करस्य विभूषणं कलानिधिं कान्तरूपं केयूर्मुकुटोज्ज्वलं वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विद्युतं प्रणमाम्यहं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रोल्लसन्मौलिं शशिनं प्रणमाम्यहं सर्वं जगज्जीवयसि सुधारसमयैकरै सोमदेहि ममारोग्यं सुधापूरितमण्डलं राजा त्वं ब्रह्मणानां च रमाया अपि सोदरः राजानाथस्तोषधीनां रक्षिमां रजनीकरः शङ्करस्य शिरोरत्नं सारङ्गिणस्तु विलोचनं तारकाणामधीशस्त्वं तारयास्मान् महापदः कल्याणमूर्ति वरद करुणारसवारिधे कलशोदधि सञ्जात कलानाथं कृपां कुरु हीरावर्णसमुद्भूतं चिन्तामणिसहोद्भव कामितार्थां प्रत्येहित्वं कल्पद्रुमसहोदरः श्वेताम्बरः श्वेतविभूषणाढ्यो गदाधरः श्वेतरुचिर्द्विबाहो चन्द्रः सुधात्मा वरदः किरीटी श्रेयांसि मह्यं प्रददातु देवः इदं निशाकरस्तोत्रं यः पठेत् प्रत्यहं नरः उपद्रवात् समुच्चेतो नात्र कार्याविचार आग्नेयभागे सरथो दशाश्वश्चात्रि यजो यामो नदीशश्च प्रत्यङ्मुखस्तश्चतुरस्पीठे गदाधरो नो वतुरोहिणी स चन्द्रं नमामि वरदं शङ्करस्य विभूषणं कलानिधिं कान्तरूपं केयूर्मुकुटोज्ज्वलं वरदं वन्द्यचरणं वासुदेवस्य लोचनं वसुधाह्लादनकरं विद्युतं प्रणमाम्यहं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रोल्लसन्मौलिं शशिनं प्रणमाम्यहं सर्वं जगज्जीवयसि सुधारसमयैकरै सोमदेहि ममारोग्यं सुधापूरितमण्डलं राजा त्वं ब्रह्मणानां च रमाया अपि सोदरः राजानाथस्तोषधीनां रक्षिमां रजनीकरः शङ्करस्य शिरोरत्नं सारङ्गिणस्तु विलोचनं तारकाणामधीशस्त्वं तारयास्मान् महापदः कल्याणमूर्ति वरद करुणारसवारिधे कलशोदधि सञ्जात कलानाथं कृपां कुरु हीरावर्णसमुद्भूतं चिन्तामणिसहोद्भव कामितार्थां प्रत्येहित्वं कल्पद्रुमसहोदरः श्वेताम्बरः श्वेतविभूषणाढ्यो गदाधरः श्वेतरुचिर्द्विबाहो चन्द्रः सुधात्मा वरदः किरीटी श्रेयांसि मह्यं प्रददातु देवः इदं निशाकरस्तोत्रं यः पठेत् प्रत्यहं नरः उपद्रवात् समुच्चेतो नात्र कार्याविचारणा